అందరికీ నమస్కారం శ్రీ విష్ణు రూపాయ నమ శివాయ నిర్జల ఏకాదశి శుభాకాంక్షలు శ్రీహరి స్తోత్రం జగజ్జాలం గజత్కంఠమాలం శిరచంద్రఫాళం మహాదైత్యకాళం నభునీలకాయం దురావారమాయం సుపద్మా సహాయం భజీహం భజీహం सदाम्बूरिवासं गलत्पुष्पहासं जगत्सन्निवासं श्वेतादित्यवासं गदाचक्रशस्त्रं प्लसत्पीतवस्त्रं हसचारुवक्त्रं भजेहं भजेहम् रमाकण्ठहारं श्रुतिव्रातसारं जलान्तर्विहार दराबरहरं चिदानन्दरूपं मनोहारिरूपं ध्रुतानिकरूपं भजेहं भजेहं जराजन्महीनं परानन्दपीनम् समाधानलीलं सदैवा नवीनं जगज्जन्महेतुं सुराणीककेतुं दृढं विश्वसेतुं बजेहं बजेहं कृतां नायगानं गगादिशयानं विमुक्तेर्निदानं हरारातिमानं स्वभक् नुकूलं जगद्वृक्षमूलं निरस्तार्थशूलं भजेहं भजेहं समस्तामरेशं द्विरेपाबकेशं पावकेशं हृदाकाशदेशं सदा दिव्यदेहं विमुक्ताखिलेहं सुवैकुण्ठगेहं भजेहं भजेहम् सुराली बलिष्ठं त्रिलोकीवरिष्ठं गुरूणां गरिष्ठं कनिष्ठं सदा युद्धधीरं महावीरवीरं भवाम्बोधितीरं भजेहं भजेहम् रमावामभागं तलाविष्टनाघं कृतादीनयागं गतारागरागं मुनीन्द्रैः सुगीतं सुरैसम्परीतं गुणौ गैरतीतं भजेहं भजेहम् इदं यस्तु नित्यं समाधाय चित्तं पठेदष्टकं कण्ठहारम् మురారే సవిష్ణోర్విశోకం ధ్రువం యాతిలోకం జరాజన్మ శోకం పునర్విందే లైక్ చేయండి షేర్ చేయండి అండ్ సబ్స్క్రైబ్ చేయండి థ్యాంక్ యూ